नमस्कारः। दशमकक्ष्यायाः मणिकासंस्कृताभ्यासपुस्तकस्य अनुशिक्षणी भवतां स्वागतम्। अद्य वयं चतुर्थाभ्यासस्य झ-भागं पठामः। अस्मिन् भागे वयं नीप् इति प्रत्ययं पठामः। नीप् प्रत्ययः स्त्रीलिङ्गशब्दानां निर्माणार्थं प्रयुज्यते। प्रयोगदशायाम् अस्य ई एव अवशिष्यते, यथा देवा, नीप्, देवी इति। एतानि वाक्यानि ध्यानपूर्वकं पठामः। पुण्यजला गङ्गा नदी, जीवनदात्री प्रकृतिः रक्षणीया सदा, उपकारिणी वृत्तिः भवति खलु सज्जनानाम्, लौकिकी उन्नतिः यशः वर्धयति, यादृशी भावना सिद्धिः भवति तादृशी। एतेषु वाक्येषु भिन्नवर्णेन लिखितानि पदानि कानि? एतेषु वाक्येषु भिन्नवर्णेन लिखितानि पदानि एतानि सन्ति: नदी, दात्री, उपकारिणी, लौकिकी, यादृशी, तादृशी चेति। एतानि पदानि कस्य लिङ्गस्य रूपाणि सन्ति इति अधुना पश्यामः। एतानि पदानि स्त्रीलिङ्गस्य रूपाणि सन्ति। कथं ज्ञायते यत् एतानि पदानि स्त्रीलिङ्गस्य रूपाणि सन्ति? यतोहि एतेषाम् अन्ते ई प्रत्ययः दृश्यते। किम् ई इत्येव स्त्रीप्रत्ययः वर्तते? नहि, अत्र नीप् इति स्त्रीप्रत्ययः वर्तते। नीप् प्रत्यये ङकारस्य पकारस्य च लोपः भवति, अतः ई इत्येव अवशिष्यते। अतः ई इति नीप् प्रत्ययस्य एव रूपं वर्तते। नीप् प्रत्ययस्य कदा प्रयोगः क्रियते? स्त्रीलिङ्गशब्दनिर्माणाय एव नीप् प्रत्ययस्य प्रयोगः क्रियते। यदा नदा, नीप्, नदी इति ईकारान्तस्त्रीलिङ्गशब्दः भवति। नीप् प्रत्ययान्तशब्दानां रूपाणि कथं प्रचलन्ति? नीप् प्रत्ययान्तशब्दानां रूपाणि नदीशब्दवत् प्रचलन्ति। अधुना वयं नदी, दात्री, उपकारिणी, लौकिकी, यादृशी, तादृशी च उपर्युक्तानां भिन्नवर्णपदानां परिचयं प्राप्नुमः। अत्र एका तालिका वर्तते। अस्यां तालिकायां पदानि, मूलशब्दाः, प्रत्ययः, निर्मितशब्दः, विभक्तिः, वचनञ्च उपर्युक्तशब्दानां दर्शनीयम् अस्ति। प्रथमं पदं वर्तते नदी इति। अस्य मूलशब्दः वर्तते नद इति। अस्मिन् प्रत्ययः वर्तते नीप् इति। नीप् प्रत्यययोजनेन पदं भवति नदी इति। नदीशब्दे प्रथमा विभक्तिः एकवचनञ्च वर्तते। द्वितीयं पदं वर्तते दात्री इति। अस्य मूलशब्दः वर्तते दातृ। अस्मिन् प्रत्ययः वर्तते नीप्। नीप् प्रत्यययोजनेन पदं भवति दात्री। दात्रीशब्दे प्रथमा विभक्तिः एकवचनञ्च वर्तते। तृतीयं पदं वर्तते उपकारिणी इति। अस्य मूलशब्दः वर्तते उपकारिन्। अस्मिन् प्रत्ययः वर्तते नीप्। नीप् प्रत्यययोजनेन पदं भवति उपकारिणी। उपकारिणी शब्दे प्रथमा विभक्तिः एकवचनञ्च वर्तते। चतुर्थं पदं वर्तते लौकिकी इति। अस्य मूलशब्दः वर्तते लौकिका। अस्मिन् प्रत्ययः वर्तते नीप्। नीप् प्रत्यययोजनेन पदं भवति लौकिकी। लौकिकी शब्दे प्रथमा विभक्तिः एकवचनञ्च वर्तते। पञ्चमं पदं वर्तते
यादृशी इति। अस्य मूलशब्दः वर्तते यादृश। अस्मिन् प्रत्ययः वर्तते नीप्। नीप् प्रत्यययोजनेन पदं भवति यादृशी। यादृशी इति शब्दे प्रथमा विभक्तिः एकवचनं च वर्तते। षष्ठं पदं वर्तते तादृशी इति। अस्य मूलशब्दः वर्तते तादृश। अस्मिन् प्रत्ययः वर्तते नीप्। नीप् प्रत्यययोजनेन पदं भवति तादृशी। तादृशी इति शब्दे प्रथमा विभक्तिः एकवचनं च वर्तते। मित्राणि, तालिकां पठित्वा अस्माभिः ज्ञातम् नीप् स्त्रीप्रत्ययः अस्ति। प्रयोगदशायाम् अस्य इ एव अवशिष्यते। स्त्रीलिङ्गशब्दनिर्माणाय नीप् प्रत्ययः प्रयुज्यते। यथा लौकिका, नीप्, लौकिकी इति। नीप् प्रत्ययान्तशब्दानां रूपाणि नदीशब्दवत् भवन्ति। अधुना उदाहरणम् अनुसृत्य ईकारान्तस्त्रीलिङ्गशब्दान् रचयामः। यथा देव इति मूलशब्दः वर्तते। नीप् इति प्रत्ययः वर्तते। अनयोः योजनेन देवी इति स्त्रीलिङ्गपदं भवति। एवमेव अन्यानि पदानि अपि रचयामः। तरुण, नीप्, तरुणी। कुमारा, नीप्, कुमारी। त्रिलोका, नीप्, त्रिलोकी। किशोरा, नीप्, किशोरी। कर्तृ, नीप्, कर्त्री इति। कर्तृ इति ऋकारान्तशब्दः वर्तते। ऋकारान्तशब्देषु अपि नीप् प्रत्ययः भवति। जनयितृ, नीप्, जनयित्री। मनोहारिन्, नीप्, मनोहारिणी इति। मनोहारिन् इति पदं नकारान्तं वर्तते। नकारान्तशब्देषु अपि नीप् प्रत्ययः भवति। मालिन्, नीप्, मालिनी। तपस्विन्, नीप्, तपस्विनी। भवत्, नीप्, भवती इति। भवत् इति तकारान्तशब्दः वर्तते। तकारान्तशब्देषु अपि नीप् प्रत्ययः भवति। श्रीमत्, नीप्, श्रीमती। गच्छत्, नीप्, गच्छन्ति। अस्माभिः ध्यातव्यम् यत् गच्छत् इति पदे शत्रुप्रत्ययः वर्तते। शत्रुप्रत्यययुक्तः तकारः यदा भवति तदा तकारात् पूर्वं नकारः अपि योज्यते। अतः गच्छन्ति इति रूपं भवति। पचत्, नीप्, पचन्ति। नृत्यत्, नीप्, नृत्यन्ति। पश्यत्, नीप्, पश्यन्ति। वदत्, नीप्, वदन्ति। पृच्छत्, नीप्, पृच्छन्ति अथवा पृच्छति इति रूपद्वयं भवति। अत्र विकल्पेन नकारः भवति। स्पृशत्, नीप्, स्पृशन्ति। अधुना अधोलिखितेषु वाक्येषु निर्दिष्टशब्दैः सह नीप् प्रत्ययं प्रयुज्य वाक्यानि पूरयामः। अत्र मूलशब्दः नीप् प्रत्ययः च प्रदत्तः अस्ति। अनयोः मेलनेन यत् स्त्रीलिङ्गपदं निर्मीयते तत् रिक्तस्थाने पूरयामः। यथा श्रीमती हेमा नाट्योत्सवे दीपं प्रज्वालयति। अस्मिन् वाक्ये मूलशब्दः श्रीमत् इति अस्ति। श्रीमत् इति पदे नीप् प्रत्ययं प्रयुज्य श्रीमती इति स्त्रीलिङ्गपदं भवति। अतः अत्र श्रीमती इति पदं पूरितम् अस्ति। एवमेव अन्येषु पदेषु अपि पूरयामः। प्रथमं वाक्यं वर्तते वन्दना पुष्पगुच्छैः तस्याः स्वागतं करोति। अत्र कुमार इति मूलशब्दः वर्तते। नीप् प्रत्ययं प्रयुज्य स्त्रीलिङ्गपदं भवति कुमारी। अतः रिक्तस्थाने कुमारी इति पदं
पूरयामः। अधुना वाक्यं भवति कुमारी वन्दना पुष्पगुच्छैः तस्याः स्वागतं करोति। अग्रिमं वाक्यं वर्तते एका भरतनाट्यं प्रस्तौति। किशोर इति पदे नीप् प्रत्ययं प्रयुज्य किं पदं भवति? किशोर इति पदे नीप् प्रत्ययं प्रयुज्य किशोरी इति स्त्रीलिङ्गपदं भवति। अतः रिक्तस्थाने किशोरी इति पदं पूरयामः। अधुना वाक्यं भवति एका किशोरी भरतनाट्यं प्रस्तौति। अग्रिमं वाक्यं वर्तते तया सह देविका अस्ति। नृत्यत् इति पदे नीप् प्रत्ययं प्रयुज्य किं पदं भवति? नृत्यत् इति पदे नीप् प्रत्ययं प्रयुज्य नृत्यन्ती इति स्त्रीलिङ्गपदं भवति। अतः रिक्तस्थाने नृत्यन्ती इति पदं पूरयामः। अधुना वाक्यं भवति तया सह नृत्यन्ती देविका अस्ति। अग्रिमं वाक्यं वर्तते मञ्चे सुधा अस्ति। गायत् इति पदे नीप् प्रत्ययं प्रयुज्य किं पदं भवति? गायत् इति पदे नीप् प्रत्ययं प्रयुज्य गायन्ती इति स्त्रीलिङ्गपदं भवति। अतः रिक्तस्थाने गायन्ती इति पदं पूरयामः। अधुना वाक्यं भवति मञ्चे गायन्ती सुधा अस्ति। अन्तिमं वाक्यं वर्तते एषा नाट्यप्रस्तुतिः। मनोहारिन् इति पदे नीप् प्रत्ययं प्रयुज्य किं पदं भवति? मनोहारिन् इति पदे नीप् प्रत्ययं प्रयुज्य मनोहारिणी इति स्त्रीलिङ्गपदं भवति। अतः रिक्तस्थाने मनोहारिणी इति पदं पूरयामः। अधुना वाक्यं भवति मनोहारिणी एषा नाट्यप्रस्तुतिः। अधुना अधोलिखितेषु वाक्येषु भिन्नवर्णपदेषु मूलशब्दं स्त्रीप्रत्ययञ्च पृथक्कृत्य लिखामः। यथा हसन्ती विभा स्वसखीम् अमिलत्। अस्मिन् वाक्ये हसन्ती इति पदं भिन्नवर्णेन लिखितम् अस्ति। अस्मिन् पदे हसत् इति मूलशब्दः अस्ति। नीप् इति प्रत्ययः अस्ति। एवमेव अन्येषु पदेषु अपि वर्तते। अधुना एतानि वाक्यानि पठामः। तदैव एका तरुणी विभाम् अपृच्छत् किम् इयं तव सखी कुमारी भावना अस्ति? अहो एतादृशीं सखीं प्राप्य त्वं धन्या असि। तया बस्यानात् पतन्ती बाला रक्षिता। एतेषु वाक्येषु भिन्नवर्णपदानि कानि सन्ति? एतेषु वाक्येषु भिन्नवर्णपदानि एतानि सन्ति तरुणी, कुमारी, एतादृशीं, पतन्ती च। अधुना एतेषां पदानां मूलशब्दं प्रत्ययञ्च पृथक् कुर्मः। तरुणी इति पदे मूलशब्दः वर्तते तरुण इति, प्रत्ययः वर्तते नीप् इति। कुमारी इति पदे मूलशब्दः वर्तते कुमार इति, प्रत्ययः वर्तते नीप्। एतादृशीम् इति पदे मूलशब्दः वर्तते एतादृश इति, प्रत्ययः वर्तते नीप् इति। पतन्ती इति पदे मूलशब्दः वर्तते पतत् इति, प्रत्ययः वर्तते नीप् इति। अधुना अधोलिखितेषु वाक्येषु स्त्रीप्रत्ययान्तं पदं चित्वा कोष्ठके पृथक् पृथक् लिखामः। अधुना एतानि वाक्यानि पठामः। मधुरा वाणी प्रीणयति मनः। सतां बुद्धिः हितकारिणी भवति। सत्सङ्गतिः सर्वत्र दुर्लभा। उपकारकर्त्री प्रकृतिः धन्या। कुलाङ्गना सदा सम्मानस्य अधिकारिणी।
नैतिकी शिक्षा आवश्यकी। अधुना टाप्रत्ययान्तपदानि चित्वा कोष्ठके लिखामः। एतेषु वाक्येषु टाप्रत्ययान्तपदानि कानि? एतेषु वाक्येषु टाप्रत्ययान्तपदानि सन्ति मधुरा, दुर्लभा, धन्या, कुलाङ्गना च इति। अधुना नीप्रत्ययान्तपदानि चित्वा कोष्ठके लिखामः। एतेषु वाक्येषु नीप्रत्ययान्तपदानि कानि? एतेषु पदेषु नीप्रत्ययान्तपदानि सन्ति हितकारिणी, उपकारकर्त्री, अधिकारिणी, नैतिकी, आवश्यकी च इति। मित्राणि, अस्मिन् पाठे अस्माभिः अधीतं यत् नीप्रत्ययः स्त्रीप्रत्ययः अस्ति। नीप्रत्ययस्य प्रयोगदशायाम् इ इत्येव अवशिष्यते। नीप्रत्ययः स्त्रीलिङ्गशब्दानां निर्माणाय भवति। नीप्रत्ययस्य रूपाणि नदीशब्दवत् भवन्ति। यदा शत्रुप्रत्ययान्तशब्दैः सह नीप्रत्ययः योज्यते तदा अन्तिमात् त वर्णात् पूर्वं न इति वर्णस्य आगमः भवति। यथा गम्, शत्रु, गच्छत्, नीप्, गच्छन्ति इति। एवम् अनेन सह चतुर्थाभ्यासस्य झ-भागः समाप्तः भवति। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।